एकविषयं च श्रुत्वा त्वमतीव गर्विता अनुभवामि। अहं वस्त्रम् इच्छामि। वस्त्रं ददातु। त्वं मम मित्रं न? वस्त्रं ददातु। आमां ददामि। आगच्छ आगच्छ। तिष्ठ। अहं यत्किमपि वस्त्रं न इच्छामि। अहं पटवस्त्रम् इच्छामि। पटवस्त्रम्। पटवस्त्रम्? आम्। पटवस्त्रं को परिधानं करोति? परिधानं करोति। अस्माकं देशस्य प्रतिनिधयो कॉमनवेल्थ क्रीडायां पटवस्त्रं परिधानं करिष्यन्ति। सत्यम्? आम्। परन्तु किमर्थम्? परिवेश रक्षणार्थम्। परिवेश रक्षणार्थे अस्माकं देशः प्रथमदेशः यः एतादृशं पदक्षेपं ग्रहणं करोति। उत्तमम् उत्तमम्। यतः त्वं माम् एतादृशं शुभवार्तां यच्छसि ततः अहं पटवस्त्रं न पटसूतं ददामि। धन्यवादः। And you